ॐ गणानां त्वा गणपतिगुं हवामहे कविं कवीनामुपमस्रवस्तमं ज्येष्ठराजं ब्रह्मणस्पद आनुशृण्वन्नोतिभिः सीदसादनम् ॐ श्रीमहागणाधिपतये नमः। प्रणो देवी सरस्वती वाजेभिर्वाजनीवती धीनामवित्र्यवतु श्रीमहासरस्वत्यै नमः। श्रीगुरुभ्यो नमः। हरिः ॐ। ॐ नमो भगवते रुद्राय। अधातः पञ्चाङ्गरुद्राणान्यासपूर्वकं जपहोमार्चनाभिषेकविधिं व्याख्यास्यामः। ओङ्कारमन्तसंयुक्तं नित्यं ध्यायन्ति योगिनः कामदं मोक्षदं तस्मै ओङ्काराय नमो नमः। नमस्ते देवदेवेश नमस्ते परमेश्वर नमस्ते वृषभारूढनकाराय नमो नमः। ॐ भूर्भुवस्सुवः ॐ नमस्ते रुद्रमन्यव उतो तैषवे नमः। नमस्ते अस्तु धन्वने बाहुभ्यामुतते नमः। यात ईशः शिवतमा शिवं बभूवते धनुः शिवा शरव्याया तव तयानो रुद्रमृडया। ॐ नमो भगवते रुद्राय। नम ॐ पूर्वाङ्गरुद्राय नमः। महादेवं महात्मानं महापातकनाशनं महापापहरं वन्दे मकाराय नमो नमः। ॐ भूर्भुवस्सुवः ॐ निधनपतये नमः। निधनपतान्तिकाय नमः। ऊर्ध्वाय नमः। ऊर्ध्वलिङ्गाय नमः। हिरण्याय नमः। हिरण्यलिङ्गाय नमः। सुवर्णाय नमः। सुवर्णलिङ्गाय नमः। दिव्याय नमः। दिव्यलिङ्गाय नमः। भवाय नमः। भवलिङ्गाय नमः। सर्वाय नमः। सर्वलिङ्गाय नमः। शिवाय नमः। शिवलिङ्गाय नमः। ज्वलाय नमः। ज्वललिङ्गाय नमः। आत्माय नमः। आत्मलिङ्गाय नमः। परमाय नमः। परमलिङ्गाय नमः। एतः सोमस्य सूर्यस्य सर्वलिङ्गग्स्थापयति पाणिमन्त्रं पवित्रम्। ॐ नमो भगवते रुद्राय। मम ॐ दक्षिणाङ्गरुद्राय नमः। शिवं शान्तं जगन्नाथं लोकानुग्रहकारणं शिवमेकं परं वन्दे शिकाराय नमो नमः। ॐ भूर्भुवस्सुवः ॐ शिं अपयितु मृत्युरमृतन्न आगन् वैवस्वतो नो अभयं कृणोतु परणं वनस्पतेरिवाभिनस्सीयतागुं रयः सचतान्नस्य श्रीपतिः। ॐ नमो भगवते रुद्राय। सिं ॐ पश्चिमाङ्गरुद्राय नमः। वाहनं वृषभो यस्य वासुकी कण्ठभूषणं वामे शक्तिधरं वन्दे वकाराय नमो नमः। ॐ भूर्भुवस्सुवः ॐ वां प्राणानां ग्रन्थिरचिरुद्रो मा विशान्तकः तेनान्नेन आप्यायस्व। नमो रुद्राय विष्णवे मृत्युर्मे पाहि। ॐ नमो भगवते रुद्राय। वां ॐ उत्तराङ्गरुद्राय नमः। यत्र कुत्रस्त्यतं देवं सर्वव्यापिनमीश्वरं यल्लिङ्गं पूजयेन्नित्यं जकाराय नमो नमः। ॐ भूर्भुवस्सुवः ॐ यं यो रुद्रो अग्नौ यो अप्सु यवोषधीषु यो रुद्रो विश्वा भुवना विवेश तस्मै रुद्राय नमो अस्तु। ॐ नमो भगवते रुद्राय। यं ॐ ऊर्ध्वाङ्गरुद्राय नमः। ॐ भूर्भुवस्सुवः ॐ तत्पुरुषाय विद्महे महादेवाय धीमहि तन्नो रुद्रः प्रचोदयात्। संवर्ताग्नतटिप्रदीप्तकनकप्रस्पद्दितेजोमयं गम्भीरध्वनिसामवेदजनकं ताम्राधरं सुन्दरम् अद्देन्दुद्दितिलोलपिङ्गलजटाभारप्रबद्धोरगं वन्दे सिद्धसुरासुरेन्द्रनमितं पूर्वं मुखं शूलिनः। ॐ नमो भगवते रुद्राय। नम ॐ पूर्वमुखाय नमः। ॐ भूर्भुवस्सुवः ॐ अघोरेभ्यो घोरघोरतरेभ्यः सर्वेभ्यः सर्वेभ्यो नमस्ते अस्तु रुद्ररूपेभ्यः। कालाभ्रभराञ्जनद्युतिनिभं व्यावृत्तपिङ्गेक्षणं कर्णोद्भासितभोगिमस्तकमणिप्रोद्गीर्णदंशाङ्कुरं सर्पप्रोतकपालसुक्तिसकलौ याकीर्णसच्छेखरं वन्दे दक्षिणमीश्वरस्य कुटिलभ्रूभङ्गरौद्रं मुखम्। ॐ नमो भगवते रुद्राय। मम ॐ दक्षिणमुखाय नमः। ॐ भूर्भुवस्सुवः ॐ शिं सद्यो जातं प्रपद्यामि सद्यो जाताय वै नमो नमः। भवे भवेनाति भवे भवस्ममां भवोद्भवाय नमः।
प्रालेयाचलमिन्दुकुन्दधवलं गोक्षीरफेनप्रभं भस्माभ्यक्तमनङ्गदेहदहनज्वालावलीलोचनं ब्रह्मेन्द्रादिमरुद्घनैस्तुतिपदैरभ्यर्चितं योगिभिः वन्देऽहं सकलं कलङ्करहितं स्थाणोर्मुखं पश्चिमम् ॐ नमो भगवते रुद्राय सिं ॐ पश्चिममुखाय नमः ॐ भूर्भुवस्सुवः ॐ वां वामदेवाय नमो ज्येष्ठाय नमः श्रेष्ठाय नमो रुद्राय नमः कालाय नमः कलविकरणाय नमो बलविकरणाय नमो बलाय नमो बलप्रमदनाय नमः सर्वभूतधमनाय नमो मनोन्मनाय नमः गौरं कुङ्कुमपङ्किलं शिथिलकं व्यापाण्डुगण्डस्थलं भ्रूविक्षेपकटाक्षवीक्षसः संसक्तकरुणोत्पलं स्निग्धं बिम्बफलाधरं प्रहसितं नीलालकालङ्कृतं वन्दे पूर्णशशाङ्कमण्डलनिभं वक्त्रं हरस्योत्तरम् ॐ नमो भगवते रुद्राय वां ॐ उत्तरमुखाय नमः ॐ भूर्भुवस्सुवः ॐ यम् ईशानः सर्वविद्यानामीश्वरः सर्वभूतानां ब्रह्माधिपतिर्ब्रह्मणोऽधिपतिर्ब्रह्मा शिवो मे अस्तु सदाशिवो व्यक्ताव्यक्तगुणेतरं परतरं सत्यं च तत्त्वात्मकं तस्मादुत्तमतत्त्वमक्षरमिति ध्येयं सदा योगिभिः ओङ्कारादिसमस्तमन्त्रजनकं सूक्ष्मादिसूक्ष्मं परं शान्तं पञ्चममीश्वरस्य वदनं खव्यापि तेजोमयम् ॐ नमो भगवते रुद्राय यम् ॐ ऊर्ध्वमुखाय नमः पूर्वे पशुपतिः पातु दक्षिणे पातु शङ्करः पश्चिमे पातु विश्वेशो नीलकण्ठस्तदोत्तरे ऐशान्यां पातु मां सर्वो ह्याग्नेयां पार्वतीपतिः नैऋत्यां पातु मां रुद्रो वायव्यान्नीललोहितः ऊर्ध्वे त्रिलोचनः पातु अधरायां महेश्वरः एताभ्यो दशदिग्भ्यस्तु सर्वतः पातु शङ्करः नारुद्रो रुद्रमच्चयेतु न्यासपूर्वकं जपनोमार्चनाभिषेकविधिं व्याख्यास्यामः या ते रुद्रशिवा तनूरघोरा पापकाशिनी तया नस्तनुवासन्तमया गिरिशन्ताभिषाकशीः शिखायै नमः अस्मिन् महत्यर्णवेऽन्तरिक्षे भवा अधि तेषागुं सहस्रयोजने वदन्वानि तन्मसि शिरसे नमः सहस्राणि सहस्रशो ये रुद्रा अधिभूम्यां तेषागुं सहस्रयोजने वदन्वानि तन्मसि ललाटाय नमः अगुंसस्सुषिषद्वसुरन्तरिक्षसद्दोता वेदिशदतिधुर्धुरो न सतु नुसद्वरसदुतसब्जो मसदब्जा गोजारुतजा अद्रिजारुतं बृहतो भ्रुवोर्मध्याय नमः त्र्यम्बकय्यजामहे सुगन्धिं पुष्टिवर्धनम् उर्वारुकमिव बन्धनान् मृत्योर्मुक्षीयमामृतातु नेत्राभ्यां नमः नमस्रुत्याय च पथ्याय च नमः काट्याय च नीप्याय च नमः सोऽध्याय च सरस्याय च नमो नाध्याय च वैशन्ताय च करणाभ्यां नमः मानस्तोके तनये मान आयुषिमानो गोषुमानो अश्वेषु रीरिषः वीरान्मानो रुद्रभामितो वधीर्हविष्मन्तो नमसा विधेमते नासिकाभ्यां नमः अवतत्यदनुस्त्वगुं सहस्राक्षशितेषुधे निशीर्यशिल्याणां मुखा शिवो नः सुमना भवा मुखाय नमः नीलग्रीवासितिकण्ठाः सर्वा अधः क्षमाचराः तेषागुं सहस्रयोजने वदन्वानि तन्मसि कण्ठाय नमः नीलग्रीवासितिकण्ठादिवगुं रुद्रा उपसृताः तेषागुं सहस्रयोजने वदन्वानि तन्मसि उपकण्ठाय नमः नमस्ते अस्त्वायुधाय नातताय दृष्णवे उभाभ्यामुतते नमो बाहुभ्यां तव दन्वने बाहुभ्यां नमः या ते हेतिर्मीडिष्टमहस्ते बभूवते धनुः तयास्मान् विश्वतस्त्वमयक्ष्मया परिभुजाम् उपबाहुभ्यां नमः परिणो रुद्रस्य हेतिर्धृणक्तु परित्वेषस्य धुर्मतिरघायोः अवस्थिरामगवद्यस्तनुष्वमीड्वस्तोकाय तनयाय मृडया मणिबन्धाभ्यां नमः ये तीर्धानि प्रचरन्तु शुकावन्तो निषङ्गिनः तेषागुं सहस्रयोजने वदन्वानि तन्मसि अस्ताभ्यां नमः
सद्यो जातं प्रपद्यामि सद्यो जाताय वै नमो नमः भवे भवेनाति भवे भवस्व मां भवोद्भवाय नमः अङ्गुष्ठाभ्या नमः वामदेवाय नमो ज्येष्ठाय नमः श्रेष्ठाय नमो रुद्राय नमः कालाय नमः कलविकिरणाय नमो बलविकिरणाय नमो बलाय नमः नमो फलप्रमदनाय नमः सर्वभूतदमनाय नमो मनोन्मनाय नमः तर्जनेभ्यः नमः अघोरेभ्यो घोरघोरतरेभ्यः सर्वेभ्यः सर्वेभ्यो नमस्ते अस्तु रुद्ररूपेभ्यः मध्यमाभ्या नमः तत्पुरुषाय विद्महे महादेवाय धीमहि तन्नो रुद्रप्रचोदयातु अनामिकाभ्या नमः ईशानः सर्वविद्यानाम् ईश्वरः सर्वभूतानां ब्रह्माधिपतिर्ब्रह्मणोऽधिपतिर्ब्रह्मा शिवो मे अस्तु सदाशिवो कनिष्ठिकाभ्या नमः नमो हिरण्यबाहवे हिरण्यवर्णाय हिरण्यरूपाय हिरण्यपतयेऽम्बिकापतये उमापतये पशुपतये नमो नमः करतलकरपृष्ठाभ्या नमः नमो वक्किरिकेभ्यो देवानागुं हृदयेभ्यः हृदयाय नमः नमो गणेभ्यो गणपतिभ्यश्च वो नमः पृष्ठाय नमः नमस्तक्षभ्यो हृदकारेभ्यश्च वो नमः कक्षाभ्या नमः नमो हिरण्यबाहवे सेनान्ये दिशाञ्च पतये नमः पार्श्वाभ्या नमः विज्यं धनुः कपर्दिनो विशल्यो बाणवागुं उत अनीसन्नस्येषव आबुरस्य निसङ्गतिः जठराय नमः हिरण्यगर्भः समवर्तताग्रे भूतस्य जातपतिरेक आसीत् सदाधार पृथिवीं ध्यामुते मां कस्मै देवाय हविषा विधेमां नाभ्यै नमः मीडिष्टमशिवतमशिवो नः सुमना भव परमे वृक्ष आयुधन्निधाय कृत्यं वसान आचर पिनाकं बिभ्रदागहि कठ्यै नमः ये भूतानामधिपतयो विशिकाशक्कवर्धिनः तेषागुं सहस्रयोजने वदन्वानि तन्मसि गुह्याय नमः ये अन्नेषु विध्यन्ति पात्रेषु पिबतो जनानो तेषागुं सहस्रयोजने वदन्वानि तन्मसि अण्डाभ्या नमः सचिराजातवेदा अक्षरं परमं पदं वेदानागुं शिरवुत्तमं जातवेदसे शिरसि माता ब्रह्मभूर्भुवस्सु वरो अपानाय नमः मानो महान्तमुतमानो अर्भकं मानवुक्षन्तमुतमानवुक्षितं मानो वधे पितरं मोतमातरं प्रियामाणस्तनुवो रुद्ररीरिषः ऊरुभ्यान्नमः एष ते रुद्रभागस्तञ्जुजस्वतेनावसेन परो मूजवतो ते ह्यवत तदन्वा पिनाकहस्तकृत्यवासाः जानुभ्यां नमः सगुं सृष्टसि सोमपा बाहुषद्यो ऊर्ध्वधन्वा प्रतिहिता विरस्ता बृहस्पते परिदीयारधेन रक्षोहामित्रागुम् अपबाधमानः जङ्गाभ्या नमः विश्वम्भूतं भुवनं चित्रं बहुधा जातं जायमानं च यतो सर्वो ह्येष रुद्रस्तस्मै रुद्राय नमो अस्तु गुल्पाभ्या नमः ये पथां पथिरक्षय ऐलवृता युव्युतः तेषागुं सहस्रयोजने वदन्वानि तन्मसि पादाभ्या नमः अध्यवोचदधिवक्ता प्रथमो दैव्यो विशको अहीगुश्च सर्वाञ्जम्बयन् सर्वाश्च यातु धान्यः कवचाय नमः नमो भिल्मिने च कवचिने च नमस्रुताय च श्रुतसेनाय च उपकवचाय नमः नमो अस्तु नीलग्रीवाय सहस्राक्षाय मीडुषे अथो ये अस्य सत्त्वानो हन्तेभ्यो करन्नमः नेत्रत्रयाय वौषटो प्रमुञ्च दन्वनस्त्वमुभयोरात्नियोर्ज्यां याश्च ते हस्तैषवः पराता भगवो वपा अस्त्राय पटो य एतावन्तश्च भूयागुंसश्च दिशो रुद्रावितस्तिरे तेषागुं सहस्रयोजने वदन्वानि तन्मसि इति दिग्बन्धः नमो भगवते रुद्रायेत नमस्कारान्यसेतु ॐ मूर्ध्न्यै नमः नं नासिकायै नमः ॐ ललाटाय नमः भं मुखाय नमः गं कण्ठाय नमः वं हृदयाय नमः तें दक्षिणहस्ताय नमः रुं वामहस्ताय नमः रुं वामहस्ताय नमः द्राम्नाभ्यै नमः यं पादाभ्यां नमः सद्यो जातं प्रपद्यामि सद्यो जाताय वै नमो नमः भवे भवेनाति भवे भवस्व मां भवोद्भवाय नमः पादाभ्यां नमः
वामदेवाय नमो ज्येष्ठाय नमः श्रेष्ठाय नमो रुद्राय नमः कालाय नमः कलविकिरणाय नमो बलविकिरणाय नमो बलाय नमो बलप्रमदनाय नमः सर्वभूतदमनाय नमो मनोन्मनाय नमः ऊर्भ्या नमः अघोरेभ्यो दघोरेभ्यो घोरघोरतरेभ्यः सर्वेभ्यः सर्वेभ्यो नमस्ते अस्तु रुद्ररूपेभ्यः हृदयाय नमः तत्पुरुषाय विद्महे महादेवाय धीमहि तन्नो रुद्रप्रचोदयातु मुखाय नमः ईशानः सर्वविद्यानामीश्वर सर्वभूतानां ब्रह्माधिपतिर्ब्रह्मणोऽधिपतिर्ब्रह्मा शिवो मे अस्तु सदाशिवो मूर्ध्न्यै नमः अस्य श्रीहंसगायत्री स्तोत्रमहामन्त्रस्य आत्मा ऋषिः परमात्मा देवता अव्यक्तगायत्री छन्दः हंसगायत्री प्रसादसिद्ध्यद्दे हंसगायत्री जपे विनियोगः हंसाम् अङ्गुष्ठाभ्या नमः हंसीं तर्जनीभ्या नमः हंसों मध्यमाभ्य नमः हंसैं अनामिकाभ्य नमः हंसौं कनिष्ठिकाभ्य नमः हंसः करतलकरुष्ठाभ्या नमः हंसां हृदयाय नमः हंसीं शिरसे स्वाहा हंसों शिखायै वषटों हंसैं कवचाय हुं हंसौं नेत्रत्रयाय वौषटों हंसहस्राय पटों ॐ भूर्भुवः सुवरोमिति दिग्बन्धः गमागमस्तं गमनादिशून्यं चिद्रूपदीपं तिमिरापहारं पश्यामि ते सर्वजनान्तरस्तन्नमामि हंसं परमात्मरूपं देहो देवालयप्रोक्तो जीवो देवः सनातनः तदेतज्ञर्माल्यं सोऽहं भावेन पूजयेतु हंस हंस परमहंसः सोऽहं हंसः सोऽहं हंसः हंस हंसाय विद्महे परमहंसाय धीमहि तन्नो हंस प्रचोदयातु हंस हंसाय विद्महे परमहंसाय धीमहि तन्नो हंस प्रचोदयातु हंस हंसाय विद्महे परमहंसाय धीमहि तन्नो हंस प्रचोदयातु हंस हंसेति यो ब्रूयाधंसो नाम सदाशिवः एवं न्यासविधिं कृत्वा ततः सम्पुटमारभेतु ॐ भूर्भुवः स्वः ॐ त्रातारमिन्द्रमवितारमिन्द्रगुं हवे हवे सुहवगुं सोरमिन्द्रम् उवेणुचक्रं पुरोहोतमिन्द्रग्स्वस्ति नो मघवादात्विन्द्रः ॐ नमो भगवते रुद्राय ॐ पूर्वदिग्भागे इन्द्राय नमः ॐ भूर्भुवः स्वः ॐ नं त्वन्नो अग्ने वरुणस्य विद्वान् देवस्य हेडो वयाचेष्ठाः यजिष्ठो वर्णितमस्सोऽशुचानो विश्वाद्वेषागुंसि पमनुबुद्ध्यस्मतो ॐ नमो भगवते रुद्राय नम ॐ आग्नेयदिग्भागे अग्नये नमः ॐ भूर्भुवः स्वः ॐ सुगन्नपन्थामभयं कृणोतु यस्मिन्नक्षत्रे यमयेति राजा यस्मिन्नेनमभ्यषिञ्चन्त देवाः तदस्य चित्रगं हविषाय जामां ॐ नमो भगवते रुद्राय ॐ दक्षिणदिग्भागे यमाय नमः ॐ भूर्भुवः स्वः ॐ भं असुन्वन्तमयजमानमित्यस्तेन स्येत्यान्तस्करस्यान्वेषीम् अन्यमस्मदिच्च सातयित्या नमो देवि निरुते तुभ्यमस्तु ॐ नमो भगवते रुद्राय भं ॐ निरुतदिग्भागे निरुतये नमः ॐ भूर्भुवः स्वः ॐ गं तत्त्वायामि ब्रह्मणा वन्दमानस्तदा आस्ते यजमानो हविर्भिः अहेडमानो वरुणेह बोद्धुरुसगुं समान आयुप्रमोषीः ॐ नमो भगवते रुद्राय गं ॐ पश्चिमदिग्भागे वरुणाय नमः ॐ भूर्भुवः स्वः ॐ वं आनो नियुध्यस्यतनीभिरद्भरं सहस्रणीभिरुपयाहि यज्ञं वायो अस्मिन् हविषि मातयस्व यूयं पात स्वस्तिभिः सदा नः ॐ नमो भगवते रुद्राय वं ॐ वायुवदिग्भागे वायवे नमः ॐ भूर्भुवः स्वः ॐ तें वयगुं सोमव्रते तव मनस्तनोषु बिभ्रतः प्रजावन्तो अशीमहीं इन्द्राणी देवी सुभगा सुपत्नीं ॐ नमो भगवते रुद्राय तें ॐ उत्तरदिग्भागे कुबेराय नमः ॐ भूर्भुवः स्वः ॐ रुं तमीशा आनञ्जगतस्तस्तु सस्पतिं धियं जन्ममवसे होमये वयं
पोषाणो यथा वेदसामसदृधे रक्षिता परदब्धस्वस्तये ॐ नमो भगवते रुद्राय ॐ ईशानदिग्भागे ईशानाय नमः ॐ भुर्भुवस्सुवः ॐ द्राम् अस्मे रुद्रामेहना पर्वतासो वुत्रहत्ये बरहूतौ शजोषाः यः संसते स्तवते धायि वज्र इन्द्रज्येष्ठा अस्माम् अवन्तु देवाः ॐ नमो भगवते रुद्राय द्राम् ॐ ऊर्ध्वदिग्भागे आकाशाय नमः ॐ भूर्भुवस्सुवः ॐ यं स्योना पृथिवीभवा वृक्षरा निवेशनीं यच्चानः सर्मसप्रदाः ॐ नमो भगवते रुद्राय यं ॐ अधोदिग्भागे पृथिव्यै नमः ॐ भूर्भुवस्सुवः ॐ नमः शम्भवे च मयो भवे च नमः शङ्कराय च मयस्कराय च नमः शिवाय च शिवतराय च त्रातारमिन्द्रमवितारमिन्द्रगुं हवे हवे सुहवगुं सूरमिन्द्रम् उवेनुचक्रं पुरुहूतमिन्द्रग्स्वस्ति नो मघवादात्विन्द्रः नमः शम्भवे च मयो भवे च नमः शङ्कराय च मयस्कराय च नमः शिवाय च शिवतराय च ॐ नमो भगवते रुद्राय ॐ पूर्वदिग्भागे ललाटस्थाने इन्द्राय नमः ॐ भूर्भुवस्सुवः ॐ नमः शम्भवे च मयो भवे च नमः शङ्कराय च मयस्कराय च नमः शिवाय च शिवतराय च त्वन्नो अग्ने वरुणस्य विद्वान् देवस्य हेडो वयाच चेष्टाः यजिष्ठो वह्नितमस्सोऽशुषाणो विश्वाद्वेषागुंसि प्रमुग्ध्यस्मतो नमः शम्भवे च मयो भवे च नमः शङ्कराय च मयस्कराय च नमः शिवाय च शिवतराय च ॐ नमो भगवते रुद्राय ॐ आग्नेयदिग्भागे नेत्रस्थाने अग्नये नमः ॐ भूर्भुवस्सुवः ॐ नमः शम्भवे च मयो भवे च नमः शङ्कराय च मयस्कराय च नमः शिवाय च शिवतराय च सुगन्नः पन्थामभयं कृणोतु यस्मिन्नक्षत्रे यमयेति राजा यस्मिन्नेनमभ्यषिञ्चन्त देवाः तदस्य चित्रगुं हविषाय जामा नमः शम्भवे च मयो भवे च नमः शङ्कराय च मयस्कराय च नमः शिवाय च शिवतराय च ॐ नमो भगवते रुद्राय ॐ दक्षिणदिग्भागे कर्णस्थाने यमाय नमः ॐ भूर्भुवस्सुवः ॐ भं नमः शम्भवे च मयो भवे च नमः शङ्कराय च मयस्कराय च नमः शिवाय च शिवतराय च असुन्वन्तमयजमानमिच्छस्तेन स्येत्यान्तस्करस्यान्वेषीम् अन्यमस्मदिच्च सातयित्या नमो देवि निवृते तुभ्यमस्तु नमः शम्भवे च मयो भवे च नमः शङ्कराय च मयस्कराय च नमः शिवाय च शिवतराय च ॐ नमो भगवते रुद्राय भं ॐ निवृत्तिदिग्भागे मुखस्थाने निवृतये नमः ॐ भूर्भुवस्सुवः ॐ गं नमः शम्भवे च मयो भवे च नमः शङ्कराय च मयस्कराय च नमः शिवाय च शिवतराय च तत्त्वायामि ब्रह्मणा वन्दमानस्तदाशास्ते यजमानो हविर्भिः अहेडमानो वरुणे हवोदृशगुं समान आयुप्रमोषीः नमः शम्भवे च मयो भवे च नमः शङ्कराय च मयस्कराय च नमः शिवाय च शिवतराय च ॐ नमो भगवते रुद्राय गं ॐ पश्चिमदिग्भागे बाहुस्थाने वरुणाय नमः ॐ भूर्भुवस्सुवः ॐ वं नमः शम्भवे च मयो भवे च नमः शङ्कराय च मयस्कराय च नमः शिवाय च शिवतराय च आनो नियद्भ्यस्यतनेभिरद्भरं सहस्रणेभिरुपयाहि यज्ञं वायो अस्मिन् हविषि मादयस्व यूयं पात स्वस्तिभिः सदानः नमः शम्भवे च मयो भवे च नमः शङ्कराय च मयस्कराय च नमः शिवाय च शिवतराय च ॐ नमो भगवते रुद्राय वं ॐ वायुव्यदिग्भागे नासिकास्थाने वायवे नमः ॐ भूर्भुवस्सुवः ॐ ते नमः शम्भवे च मयो भवे च नमः शङ्कराय च मयस्कराय च नमः शिवाय च शिवतराय च वयगुं सोमव्रते तव मनस्तनोषु बिभ्रतः प्रजावन्तो अशीमहि इन्द्राणी देवी सुभगा सुपत्नी नमः शम्भवे च मयो भवे च नमः शङ्कराय च मयस्कराय च नमः शिवाय च शिवतराय च ॐ नमो भगवते रुद्राय तें ॐ उत्तरदिग्भागे जठरस्थाने कुबेराय नमः ॐ भूर्भुवस्सुवः ॐ ऋं
नमः शम्भवे च मयो भवे च नमः शङ्कराय च मयस्कराय च नमः शिवाय च शिवतराय च तमीश आनञ्जगतस्तस्तु षष्पतिं धियं जन्ममवसे हूमये वयं पूषाणो यदा वेदसामसद्रुधे रक्षिता परुदब्धस्वस्तये नमः शम्भवे च मयो भवे च नमः शङ्कराय च मयस्कराय च नमः शिवाय च शिवतराय च ॐ नमो भगवते रुद्राय ॐ ईशान्यदिग्भागे नाभिस्थाने ईशानाय नमः ॐ भूर्भुवस्सुवः ॐ द्रां नमः शम्भवे च मयो भवे च नमः शङ्कराय च मयस्कराय च नमः शिवाय च शिवतराय च अस्मे रुद्रामेहना पर्वतासो वृत्रहत्यै वरहूतौ शजोषाः यः शंसते स्तुवते धायि वज्र इन्द्रज्येष्ठ अस्माम् अवन्तु देवाः नमः शम्भवे च मयो भवे च नमः शङ्कराय च मयस्कराय च नमः शिवाय च शिवतराय च ॐ नमो भगवते रुद्राय ध्रां ॐ ऊर्ध्वदिग्भागे मूर्धस्थाने आकाशाय नमः ॐ भूर्भुवस्सुवः ॐ यं नमः शम्भवे च मयो भवे च नमः शङ्कराय च मयस्कराय च नमः शिवाय च शिवतराय च स्योना पृथिवी भवान् वृक्षरा निवेशनीं यच्चानः शर्मसप्रदाः नमः शम्भवे च मयो भवे च नमः शङ्कराय च मयस्कराय च नमः शिवाय च शिवतराय च ॐ नमो भगवते रुद्राय यं ॐ अधोदिग्भागे पादस्थाने पृथिव्यै नमः ॐ भूर्भुवस्सुवः ॐ विभूरसे प्रवाहणो रौद्रेणानीकेन पाहि मा आग्ने पिप्रिहि मा माहि पुंसीः ॐ नमो भगवते रुद्राय ॐ शिखास्थाने रुद्राय नमः ॐ भूर्भुवस्सुवः ॐ वह्निरसि हव्यवाहनो रौद्रेणानीकेन पाहि मा आग्ने पिप्रिहि मा माहि पुंसीः ॐ नमो भगवते रुद्राय ॐ शिरसस्थाने रुद्राय नमः ॐ भूर्भुवस्सुवः ॐ इं स्वात्रोषि प्रचेता रौद्रेणानीकेन पाहि मा आग्ने पिप्रिहि मा माहि पुंसीः ॐ नमो भगवते रुद्राय इं ॐ मूर्ध्निस्थाने रुद्राय नमः ॐ भूर्भुवस्सुवः ॐ ईं तुदोषि विश्ववेदा रौद्रेणानीकेन पाहि मा आग्ने पिप्रिहि मा माहि पुंसीः ॐ नमो भगवते रुद्राय ईं ॐ ललाटस्थाने रुद्राय नमः ॐ भूर्भुवस्सुवः ॐ उसिगसि कवि रौद्रेणानीकेन पाहि मा आग्ने पिप्रिहि मा माहि पुंसीः ॐ नमो भगवते रुद्राय ॐ नेत्रस्थाने रुद्राय नमः ॐ भूर्भुवस्सुवः ॐ अङ्गारिरसि बम्बारि रौद्रेणानीकेन पाहि मा आग्ने पिप्रिहि मा माहि पुंसीः ॐ नमो भगवते रुद्राय ॐ कर्णस्थाने रुद्राय नमः ॐ भूर्भुवस्सुवः ॐ ऋं अवस्युरसि दुवस्वान् रौद्रेणानीकेन पाहि मा आग्ने पिप्रिहि मा माहि पुंसीः ॐ नमो भगवते रुद्राय ॐ मुखस्थाने रुद्राय नमः ॐ भूर्भुवस्सुवः ॐ ह्रूं सन्ध्यूरसि मार्जालीयो रौद्रेणानीकेन पाहि मा आग्ने पिप्रिहि मा माहि पुंसीः ॐ नमो भगवते रुद्राय ॐ कण्ठस्थाने रुद्राय नमः ॐ भूर्भुवस्सुवः ॐ ऋं सम्राडसि कृशाणो रौद्रेणानीकेन पाहि मा आग्ने पिप्रिहि मा माहि पुंसीः ॐ नमो भगवते रुद्राय ॐ बाहुस्थाने रुद्राय नमः ॐ भूर्भुवस्सुवः ॐ ऋं परिषद्योऽसि वमानो रौद्रेणानीकेन पाहि मा आग्ने पिप्रिहि मा माहि पुंसीः ॐ नमो भगवते रुद्राय ॐ हृदयस्थाने रुद्राय नमः ॐ भूर्भुवस्सुवः ॐ यें प्रतक्वासि नमस्वा रौद्रेणानीकेन पाहि मा आग्ने पिप्रिहि मा माहि पुंसीः ॐ नमो भगवते रुद्राय यें ॐ नाभिस्थाने रुद्राय नमः ॐ भूर्भुवस्सुवः ॐ ऐं असमृष्टोऽसि हव्यसूदो रौद्रेणानीकेन पाहि मा आग्ने पिप्रिहि मा माहि पुंसीः ॐ नमो भगवते रुद्राय ऐं ॐ कटिस्थाने रुद्राय नमः ॐ भूर्भुवस्सुवः ॐ ऋतधामासि सुवर्ज्योति रौद्रेणानीकेन पाहि मा आग्ने पिप्रिहि मा माहि पुंसीः ॐ नमो भगवते रुद्राय ॐ ऊरुस्थाने रुद्राय नमः ॐ भूर्भुवस्सुवः ॐ ब्रह्मज्योतिरसुवर्धामा रौद्रेणानीकेन पाहि मा आग्ने पिप्रिहि मा माहि पुंसीः
ఓం నమో భగవతే రుద్రాయ ఓం ఓం జానుస్థానే రుద్రాయ నమః ఓం భూర్భువస్సువః ఓం అం అజో ఓస్యేకపాద్రౌద్రేణానీకేన పాహి మా ఆగ్నే పిపుర్హి మామాహి గుంసీః ఓం నమో భగవతే రుద్రాయ ఓం జంగాస్థానే రుద్రాయ నమః ఓం భూర్భువస్సువః ఓం అహిరసి బుద్రయో రౌద్రేణానీకేన పాహి మా ఆగ్నే పిపుర్హి మామాహి గుంసీః ఓం నమో భగవతే రుద్రాయ ఓం పాదస్థానే రుద్రాయ నమః त्वगस्तिगतैः सर्वपापैः प्रमुच्यते सर्वभूतेष्वपराजितो भवति ततो भूतप्रेतपिशाचबद्धब्रह्मराक्षसयक्षयमदूतशाकिनी डाकिनी अग्निसर्पस्वापदं चतुर्तस्करज्वराद्युपद्रवजोपघाताः सर्वे ज्वलन्तं पश्यन्तु मां रक्षन्तु यजमानं रक्षन्तु सकुटुम्बानां रक्षन्तु सर्वान् महाजनान् रक्षन्तु मनो ज्योतिर्जषदामाज्यं विच्छिन्नै यज्ञगुं समिमं ददातु या इष्टा वशचो निमुषश्चताः सन्ददामि हविषा घृतेनाम् अभोद्यग्निः समिदा जनानां प्रतिदेनुमिवायतीमुषासं यः वा इव प्रवयामुज्जिहाना प्रबाणवस्य स्रते नाकमच्चां नाभ्यै नमः अग्निर्मूर्धादिवः ककुत्पतिपृथिव्या अयम् अपागुं रेतागुं सजिन्वतीं हृदयाय नमः मूर्धानन्दिवो अरतिं पृथिव्या वै ईश्वानरमृताय जातमग्निं कविगुं सम्राजमदितिं जनानामासन्नापात्रं जनयन्त देवाः कंठाय नमः मर्माणि ते वर्मभिश्चादयामि सोमस्त्वा राजामृतेनाभिवस्ताम् उरोर्वरीयो वरिवस्ते अस्तु जयन्तं त्वामनुमदन्तु देवाः मुखाय नमः जातवेदा यदि वा पावकोऽसि वैश्वानरो यदि वा वैद्युतोऽसि सम्प्रजाभ्यो यजमानाय लोकम् ऊर्जं पुष्टिं ददव्यावुस्वा शिरसे नमः ब्रह्मात्मन्वदसृजतां तदकामयतां समात्मनापद्येति आत्मन्नात्मन्यत्यामन्त्रयतां तस्मै दशमगुं हूतप्रत्यशृणोतु सदशहूतो भवतु दशहूतो हवै नामैषः तं वा एतं दशहूतगुं सन्तं दशहूतेत्याशिक्षतो परेक्षेण दशहूतेत्याशिक्षते परोक्षेण परोक्षप्रियाय वहि देवाः आत्मन्नात्मन्यत्यामन्त्रयतां तस्मै सप्तमगुं हूतप्रत्यशृणोतु स सप्तहूतो भवतु सप्तहूतो हवै नामैषः तं वा एतगुं सप्तहूतगुं सन्तं सप्तहूतेत्याशिक्षते परोक्षेण परोक्षप्रियाय वहि देवाः आत्मन्नात्मन्यत्यामन्त्रयतां तस्मै षष्ठगुं हूतप्रत्यशृणोतु स षड्ढूतो भवतु षड्ढूतो हवै नामैषः तं वा एतगुं षड्ढूतगुं सन्तं षड्ढूतेत्याशिक्षते परोक्षेण परोक्षप्रियाय वहि देवाः आत्मन्नात्मन्यत्यामन्त्रयतां तस्मै पञ्चमगुं हूतप्रत्यशृणोतु स पञ्चहूतो भवतु पञ्चहूतो हवै नामैषः तं वा एतं पञ्चहूतगुं सन्तं पञ्चहूतेत्याशिक्षते परोक्षेण परोक्षप्रियाय वहि देवाः आत्मन्नात्मन्यत्यामन्त्रयतां तस्मै चतुर्दगुं हूतप्रत्यशृणोतु स चतुर्हूतो भवतु चतुर्हूतो हवै नामैषः तं वा एतं चतुर्हूतगुं सन्तं चतुर्हूतेत्याशिक्षते परोक्षेण परोक्षप्रियाय वहि देवाः तमब्रवीतु त्वं वै मे नेदिष्टगुं हूतप्रत्यस्रौषीः त्वयैनानाख्यातार इति तस्मानुहैनागुश्चतुर्हूतार इत्याशिक्षते तस्मा आशुश्रूषपुत्रा नागुं नेदिष्टो हृद्यतमः नेदिष्टो ब्रह्मणो भवति एवं वेद आत्मने नमः येनेदं भूतं भुवनं भविष्यत् परिगृहीतममृतेन सर्वं येन यज्ञस्त्रायते सप्तहूता तन्मे मनस्सिव सङ्कल्पमस्तु येन कर्माणि प्रचरन्ति धीरा यतो वाचा मनसा चारुयन्ति यः संयतमनुसयन्ति प्राणस्तन्मे मनस्सिव सङ्कल्पमस्तु येन कर्माण्यपशो मनीषिणे यज्ञे कृण्वन्ति विदधेषु धीराः यदपूर्वै यक्षमन्तः प्रजानां तन्मे मनस्सिव सङ्कल्पमस्तु
यत्प्रज्ञानमुत चेतोदयश्च यज्ज्योतिरन्तरमृतं प्रजासु यस्मान्नृते किञ्चन कर्म क्रियते तन्मे मनः शिवसङ्कल्पमस्तु सुसारथिरस्वानि वयन्मनुष्यान्ने नीयते सुबिर्वाजिन इव हृत्प्रतिष्ठं यदजरञ्जिष्टं तन्मे मनः शिवसङ्कल्पमस्तु यस्मिन् रुचः सामययोगं स यस्मिन् प्रतिष्ठारधनाभाविवाराः यस्मिग्गश्चित्तगुं सर्वमूतं प्रजानां तन्मे मनः शिवसङ्कल्पमस्तु यदत्र षष्ठं त्रिशतगुं सुवीरैर्यज्ञस्य गुह्यन्नवनाभमाय्यं दश पञ्चत्रिगुंशतैर्यत्परञ्च तन्मे मनः शिवसङ्कल्पमस्तु यज्जाग्रतो दूरमुदैति दैवं तदु सुप्तस्य तदैवैति दूरङ्गमं ज्योतिषां ज्योतिरेकं तन्मे मनः शिवसङ्कल्पमस्तु येनेदं विश्वं जगतो बभूव ये देवापि महतो जातवेदाः तदेवाग्निस्तमसो ज्योतिरेकं तन्मे मनः शिवसङ्कल्पमस्तु येनद्यौ पृथिवी चान्तरिक्षं च ये पर्वता प्रदिशो दिशश्च येनेदं जगद्व्याप्तं प्रजानां तन्मे मनः शिवसङ्कल्पमस्तु ये मनोहृदये च देवा ये दिव्या आपो ये सूर्यरश्मिः ते श्रोत्रे चक्षुषी सञ्चरन्तं तन्मे मनः शिवसङ्कल्पमस्तु अचिन्त्यं च प्रमेयं च व्यक्ताव्यक्तपरं च यत् सूक्ष्मतरं ज्ञेयं तन्मे मनः शिवसङ्कल्पमस्तु एकादशशतं च सहस्रं चायुतं च नुयुतं च प्रयुतं चाद्भुतं च यद्भुतं च तन्मे मनः शिवसङ्कल्पमस्तु ये पञ्चदशशतगुं सहस्रमयुतं यद्भुतं च ते अग्निसित्तेष्टकास्तगुं शरीरं तन्मे मनः शिवसङ्कल्पमस्तु वेदाहमेतं पुरुषं महान्तमादित्यवर्णं तमसः परस्तात् यस्य योनिं परिपश्यन्ति धीरास्तन्मे मनः शिवसङ्कल्पमस्तु यस्त्यैतं धीरा आपुनन्ति कवयो ब्रह्माणमेतं त्वा वृणुतुमिन्दुं स्थावरं जङ्गमं द्यौराकाशं तन्मे मनः शिवसङ्कल्पमस्तु परात् परतरं चैव यत्पराश्चैव यत्परं यत्परात् परतो ज्ञेयं तन्मे मनः शिवसङ्कल्पमस्तु परात् परतरो ब्रह्म तत्परात् परतो हरिः तत्परात् परतो दीशस्तन्मे मनः शिवसङ्कल्पमस्तु या वेदादिषु गायत्री सर्वव्यापी महेश्वरी ऋग्यजुस्सामादर्वैश्च तन्मे मनः शिवसङ्कल्पमस्तु यो वै देवं महादेवं प्रयतः प्रणवः शुचिः यः सर्ववेदैश्च तन्मे मनः शिवसङ्कल्पमस्तु प्रयतः प्रणवोङ्कारं प्रणवं पुरुषोत्तमम् ओङ्कारं प्रणवात्मानं तन्मे मनः शिवसङ्कल्पमस्तु योऽसौ सर्वेषु वेदेषु पठ्यते एह्यज ईश्वरः अकायो निर्गुणो ह्यात्मा तन्मे मनः शिवसङ्कल्पमस्तु गोविर्जिष्टन्दनेन ह्यायुषा च बलेन च प्रजया पशुभिः पुष्कराक्षं तन्मे मनः शिवसङ्कल्पमस्तु त्र्यम्बकयजामहे सुगन्धिं पुष्टिवर्धनम् उर्वारुकमिव बन्धना मृत्योर्मुक्षीयमामृता तन्मे मनः शिवसङ्कल्पमस्तु कैलासशिखरे रम्ये शङ्करस्य शिवालये देवतास्तत्र मोदन्ते तन्मे मनः शिवसङ्कल्पमस्तु कैलासशिखरावासं हिमवद्गिरिकन्यकां नीलकण्ठं त्रिनेत्रं च तन्मे मनः शिवसङ्कल्पमस्तु विश्वतश्चक्षुरुत विश्वतो मुखो विश्वतो हस्तवितवस्पतस्पातु सम्बाहुभ्यान्नमतिसम्पतत्रैर्द्या वा पृथिवी जनयन् देव एकस्तन्मे मनः शिवसङ्कल्पमस्तु चतुरो वेदानधीयेत सर्वशास्त्रमयं विदुः इतिहासपुराणान् तन्मे मनः शिवसङ्कल्पमस्तु मानस्तोकेतनये मान आयुषि मानो गोषु मानो अश्वेषु रीरिषः वीरान्मानो रुद्रभामितो वदीर्हविस्मन्तो नमसा विदेमते तन्मे मनः शिवसङ्कल्पमस्तु मानो महान्तमुतमानो अर्भकं मानवुक्षन्तमुतमानवुक्षितं मानो वधे पितरं मोतमातरं प्रिया मानस्तनुवो रुद्रश तन्मे रुद्ररीरिषस्तन्मे मनः शिवसङ्कल्पमस्तु ऋतगुं सत्यं परं ब्रह्म पुरुषं कृष्णपिङ्गलम् ऊर्ध्वरेतं विरूपाक्षं विश्वरूपाय वै नमो नमस्तन्मे मनः शिवसङ्कल्पमस्तु कद्रुद्राय प्रचेतसे मीडुष्टमाय तव्यसे वोचेमचन्तमघुं हृदे सर्वो ह्येष रुद्रस्तस्मै रुद्राय नमो अस्तु तन्मे मनः शिवसङ्कल्पमस्तु ब्रह्मजज्ञानं प्रथमं पुरस्ताद्विसीमतः सुरुचो वेन आवह सबुद्धिया उपमा अस्य विष्टा सतश्च योनिमसतश्च विवस्तन्मे मनः शिवसङ्कल्पमस्तु
यः प्राणतो निमिषतो महित्वैकयद्राजा जगतोपभूव य ईशे अस्य द्विपदश्चतुष्पदः कस्मै देवाय हविषा विदेम तन्मे मनः शिवसङ्कल्पमस्तु या आत्मदा बलदा यस्य विश्वम् उपासते परिसय्यस्य देवाः यस्य छायामृतै यस्य मृत्युः कस्मै देवाय हविषा विदेम तन्मे मनः शिवसङ्कल्पमस्तु यो रुद्रो अग्नौ यो अप्सु य ओषधीषु यो रुद्रो विश्वा भुवना विवेश तस्मै रुद्राय नमो अस्तु तन्मे मनः शिवसङ्कल्पमस्तु गन्धद्वारान्तुरादर्शा नित्यपुष्टाङ्करीषिणीम् ईश्वरीघुं सर्वभूतानां तामिवोपह्वये श्रियं तन्मे मनः शिवसङ्कल्पमस्तु नमकञ्चमकञ्चैव पुरुषोक्तञ्च यद्विदुः महादेवञ्च तत्तुल्यं तन्मे मनः शिवसङ्कल्पमस्तु ययदघुं शिवसङ्कल्पगुं सदा ध्यायन्ति ब्राह्मणाः ते परं मोक्षं गमिष्यन्ति तन्मे मनः शिवसङ्कल्पमस्तु ॐ नमो भगवते रुद्राय शिवसङ्कल्पगुं हृदयाय नमः सहस्रशीरुषा पुरुषः सहस्राक्षः सहस्रपातुं स भूमिं विश्वतो वृत्वा अत्यतिष्ठद्दशाङ्गुलं पुरुष ये वेदगुं सर्वं यद्भूतै यच्च भव्यम् उतामृतत्तस्येषाणः यदन्नेनातिरोहति एतावानस्य महिमा अतो जायागुश्च पूरुषः पादोऽस्य विश्वाभूतानि त्रिपादस्यामृतं दिवि त्रिपादोर्ध्वोदयत्पुरुषः पादोऽस्येह भवात् पुनः ततो विश्वङ्घ्यक्रामतो शासनानशने अभीं तस्माद्विराडजायतां विराजो अधिपूरुषः स जातो अत्यरिच्यतां पश्चाद्भूमिमधो पुरः यत्पुरुषेण हविषा देवायज्ञमतन्वतां वसन्तो अस्यासीदाज्यं ग्रीष्म यद्भस्य रद्धविः सप्तास्यासन् परिधयः त्रिसप्तसमिधः कृताः देवायज्ञं तन्वाणाः अबध्नन् पुरुषं पशुं तैयज्ञं वरेषि प्रोक्षन्नो पुरुषं जातमग्रतः तेन देवा अयजन्तां साध्या ऋषयश्च ये तस्मादिज्ञाः सर्वहुतः संवृतं वृषदाज्यं पशुगुस्तागुश्चक्रे वायुव्यानो आरण्यान् ग्राम्याश्च ये तस्मादिज्ञाः सर्वहुतः ऋचः सामानि जज्ञिरे छन्दागुं च जज्ञिरे तस्मात् यजुस्तस्मादजायतां तस्मादस्वा अजायन्ताम् एके चोभयादतः गावो हजज्ञिरे तस्माज्जाता अजावयः यत्पुरुषं व्यददुः कथिताभ्यकल्पयन् मुखं किमस्य कौ बाहु कावूरूपाधा उच्येते ब्राह्मणोऽस्य मुखमासीत् बाहुराजन्यकृतः ऊरू तदस्य यद्वैश्यः पद्यागुं शूद्रो अजायताम् चन्द्रमा मनसो जातः चक्षो सूर्यो अजायतां मुखादिन्दश्चाग्निश्च प्राणाद्वायुरजायतां नाभ्या आसीदन्तरिक्षं शीर्ष्णोऽध्यौ समवर्ततां पद्भ्यां भूमिर्दिशस्रोत्रात् तथा लोकागुम् अकल्पयन् वेदाहमेतं पुरुषं महान्तम् आदित्यवर्णं तमसस्तु पारे सर्वाणि रूपाणि विचित्य धीरः नामानि कृत्वाभिवदन् यदास्ते धाता प्रस्ताध्यमुदा जहारां चक्रप्रविद्वान् पदिचश्चतस्रः तमेवं विद्वानमृतैः भवति नान्यपन्था अयनाय विद्यते यज्ञेन यज्ञमयजन्त देवाः तानि धर्माणि प्रथमान्यासन् तेह नाकं महिमानः सचन्ते यत्र पूर्वे साध्याः सन्ति देवाः ॐ नमो भगवते रुद्राय पुरुषोक्तगुं शिरसे स्वाहा अद्य सम्भूत पृथिव्यैर्साच्चां विश्वकर्मणः संवर्तताधीं तस्य त्वष्ठा विदधद्रूपमेति तत्पुरुषस्य विश्वमाजानमग्रे वेदाहमेतं पुरुषं महान्तम् आदित्यवर्णं तमसः परस्तात् तमेवं विद्वानमृतैः भवति नान्यपन्था विद्यते यनायां प्रजापतिश्चरितगर्भे अन्तः अजायमानो बहुधा विजायते तस्य धीरा परिजानन्ति योनिं मरीचीनां पदमिच्छन्ति वेदसः
यो देवेभ्य आतपति यो देवानां पुरोहितः पूर्वो यो देवेभ्यो जातः नमो ऋचाय ब्राह्मये ऋचं ब्राह्मं जनयन्तः देव अग्रे तदब्रुवन् यस्तवैवं ब्राह्मणो विद्यात् तस्य देव असन्वसे ह्रीश्च ते लक्ष्मीश्च पत्न्यो अहोरात्रे पार्श्वे नक्षत्राणि रूपम् अस्मिनव्यात्तम् इष्टं मनिषाणाम् अमुं मनिषाणां सर्वं मनिषाणाम् ॐ नमो भगवते रुद्राय उत्तरनारायणगुंसिखायै वषट् आशुस्यशानो वृषभो न युध्नो घना घनः क्षोभनसर्षणीनां सङ्क्रन्दनो निमिष एकवीरस्य तगुंसेन अजयः साकमिन्द्रः सङ्क्रन्दनेन निमिषेण जुष्णुना युत्कारेण दुश्यवनेन दुष्णुना तदिन्द्रेण जयतसः सह द्वैयुधो नरहिषुहस्तेन वृष्णा सहिषुहस्तैः सनिसङ्गिभिर्वसे सग्गुःषष्टा सयुध इन्द्रो गणेन सगुं षष्ठसु सोमपा बाहुषद्योर्ध्वदन्वा प्रतिहिताभिरस्ता बृहस्पते परिधीया रथेन रक्षोहा मित्रागुम् अपबाधमानः प्रभञ्जन् सेना आप्रवृणो युधा जयन्नस्माकमेध्यवितारधानां गोत्रभिदं गोविदं वज्रबाहुं जयन्तमज्ञप्रमुणन्तमोजसां यमगुं स जाता अनुवीरयद्वमिन्द्रगुं सकायोऽनुसगुं रबद्धं बलविज्ञायष्टविरप्रवीरः सहस्वान् वाजी सहमानवुग्रह अभिवीरो अभिसत्त्वा सहोजा जैत्रमिन्द्ररदमातिष्ठगोवितो अभिगोत्राणि सहसा गाहमानो दायो वीरश्च तमन्युरिन्द्रः दुश्चवनपृतनाषाढयुध्योऽस्माकगुंसेन अवतु प्रयुस्सु इन्द्र आसान्नेता बृहस्पतिर्दक्षिणा यज्ञपुर एतु सोमः देवसेनानामभिभञ्जतीनां जयन्तीनां मरुतो यन्त्वग्रे इन्द्रस्य वृष्णो वरुणस्य राज्ञ आदित्यानां मरुतागुं शर्दवुग्रं महामनसा भुवनच्चवानां घोषो देवानां जयतामुदस्तात् अस्माकमिन्द्रः समृतेषु द्वजेष्वस्माकय्या इषवस्ता जयन्तु अस्माकं वीरा उत्तरे भवन्त्वस्मानुदेवा अवताहवेषु उद्दर्शयमगवन्नायुधान्युः सत्तनां मामकानां महागुंसीम् उद्वृत्रहन् वाजिनान् युद्रदानां जयतामेतु घोषः उपप्रेतजयता नरस्थिरा वस्सन्तु बाहवः इन्द्रो वस्यर्म यच्चत्वना दृश्या यदा सदाम् अवसृष्टा परापदशरव्ये ब्रह्म सगुंसितां गच्छामित्रान् प्रविश महिषान् कञ्चनोचिषः मर्माणि ते वर्मभिश्चादयामि सोमस्त्वा राजामृतेनाभिवस्ताम् उरोर्वरीयो वरिवस्ते अस्तु जयन्तं त्वामनुमदन्तु देवाः यत्र बाणाः सम्पतन्ति कुमाराभिषिका इव इन्द्रो नस्तत्र वृत्रः विश्वः शर्म यच्छतु असुरा न जयन्ततः प्रतिरदस्या प्रतिरदत्तं यदप्रतिरदन् द्वितीयो होतान् वाह प्रत्येव तेन यजमानो भ्रातृव्याम् जयत्यदो अनभिजितमेवाभिजयति दशच्चं भवति दश अक्षरा विराट् विराजेमौ लोको विदृतावनयोर्लोकयोर्विदृत्याम् अदो दश अक्षरा विराडन्नं विराट् विराज्येवान्नादे प्रतिष्ठ्यस्य तदिदं प्रतिष्ठत्यस दिव वा अन्तरिक्षमन्तरिक्षमिवाग्निद्रमाग्निद्रे ॐ नमो भगवते रुद्राय आशुश्रुषाणो अप्रतिरथं कवचायम् प्रतिपूरुषमेककपाला निर्वपत्येकमतिरिक्तय्यावन्तो गृह्या आस्मस्तेभ्यः कमकरं पशूनागुं शर्माति शर्म यजमानस्य शर्म मे यच्चैक एव रुद्रो न द्वितीया यतस्त आकुस्ते रुद्रपशुस्तञ्जुषस्त्वेषते रुद्रभागः सहस्रस्राम्बिकया तञ्जुजस्वभेजङ्गवेश्वाय पुरुषाय भेषजमदो अस्मभ्यं भेषजगुं सुभेषसै यदा सते सुगं मेषाय मेष्या अव आम्बरुद्रमदिमह्यपदेवं त्र्यम्बकं यदा न श्रेयसकरद्यदानो वशसकरद्यदानः पशुमतकरद्यदानो व्यवसाय यातु त्र्यम्बकयजामहे सुगन्धिं पुष्टिवर्धनं उर्वारुकमिव बन्धना मृत्योर्मुक्षीयमामृतातु एष ते रुद्रभागस्तञ्जुस्वतेनावसेन परो मूजवतो ते ह्यवततधन्वापि नाकहस्तकृत्तिवासाः
प्रतिपूरुषमेककपाला निर्वपति जाता एव प्रजा रुद्रान्निर्वदयते एकमतिरिक्तं जनिष्यमाना एव प्रजा रुद्रान्निर्वदयते एककपाला भवन्ति एकदैव रुद्रन्निर्वदयते नाभिघारयति यदभिघारयेतु अन्तरवचारणगं रुद्रं कुर्यात् एकोल्मुखेन यन्ति तद्यरुद्रस्य बाघदेयम् इमान् दिशयन्ति एषा वै रुद्रस्य दिक् स्वायामेव रुद्रं निर्वदयते रुद्रो वा अपसुकाय आहुत्यै नातिष्ठताम् असौ ते पशुरिति निर्दिशेध्यं स्यात् यमेव द्वेष्ठीं तमस्मै पशुर्निर्दिशति यदि न द्विष्यात् आकुस्ते पशुरिति ब्रूयात् न ग्राम्यान् पशून् हिनस्तीं नारण्यान् चतुष्पदे जुहोति एष वा अग्निना षड्वीषो नाम अग्निवत्येव जुहोति मध्यमेन पर्णेन जुहोति सृग्वेषाम् अधो खलु अन्तमेनैव होतव्यम् अन्तत एव रुद्रं निर्वदयते एष ते रुद्रभागः सहस्रस्राम्बिकयेत्याह शरद्वा अस्याम्भिका स्वसां तया वा एष हिनस्तीं यगुं हिनस्तीं तयैवैनगुं सह शमयतीं भेषजङ्गव इत्याह यावन्त एव ग्राम्या पशवः तेभ्यो भेषजं करोति अव आम्बरुद्रमदिमहीत्याह आशिषमेवैतामाशास्ते त्रयम्बकयजामह इत्याह मृत्योर्मुक्षीयमामृतादिति वा वै तदाह उत्किरन्ति भगस्य लीप्सन्ते मूते कृत्वा सजन्ति यदा जनय्यते वसङ्करोति तादृगेव ततु एष ते रुद्रबाह इत्याह निरवत्यै अप्रतीक्षमायन्ति अपः परिषिञ्चति रुद्रस्यान्तरहित्यै प्रवायेते एस्मान् लोकाच्यवन्ते ये त्र्यम्बकैश्चरन्ति आदित्यं चरुं पुनरेत्य निर्वपति यं वा अदितिः अस्यामेव प्रतितिष्ठन्ति बिभ्राट् बृहत् पिबतु सोम्यै मद्वा यद्दद्यज्ञपतावविहृतम् वातजूतो यो अभिरक्षतित्मना प्रजा पुपोष प्रूता विराजति ओ नमो भगवते रुद्राय प्रतिपुरुषं बिभ्राडिति नेत्रत्रयाय वौषट् त्वमग्ने रुद्रो असुरो महो दिवस्त्वगुं सिद्धो मारुतं पृक्षयीशिषे त्वं वातैररुणैर्यासि शङ्गयस्त्वं पूषा वितपासिनुत्मनाम् आवो राजानमद्यरुद्रम् आवो राजानमद्वरस्य रुद्रगुं होतारगुं सत्ययजगुं रोदस्योः अग्निं पुरातनयत्नो रचित्ताद्धिरन्यरूपमवसे कृणुध्वम् अग्निर्होता निससादाय जीयानुपस्ते मातुः सुरभावुलोके युवा कविपुरनिष्ठरुता वा दर्ता कृष्णीनामुत मध्ययुद्धः साध्वीमगद्देववीतिन्नो अद्य यज्ञस्य जिह्वामविदामगुह्याम् स आयुरागासुरभिर्वसानो भद्रामकद्देवहूतिन्नो अध्याम् अक्रन्ददग्निस्तनयन्निवद्योः क्षामारेरिहद्विरुदः समञ्जन्नं सद्यो जज्ञानो विहीमिद्यो अख्यता रोदसी भारुणाभात्यन्तः त्वे वसूनि पूर्वनीकहोतर्दोषावस्तोरेरिरे यज्ञियासः क्षामेव विश्वा भुवनानि यस्मिन् सगुं सौभगानिद्रे पावके तुभ्यन्त अङ्गिरस्तम विश्वा सुक्षितय पृथकुम् अग्ने कामाय ये मिरे अस्यामतङ्कमग्ने तवोत्यस्यामरयुगुं रयुवः सुवीरम् अस्याम वाजमभिवाजयन्तोऽस्यामद्युम्नमजराजरन्ते श्रेष्ठैविष्टभारताग्ने द्युमन्तमाभराम् वसो पुरुस्पृहगुं रयिं सस्वितानस्तन्यतो रोचनस्त अजरेभिर्नादद्भिर्यविष्टः यः पावकपुरुतमः पुरोनिपृदोनियग्निरनुयाति वर्वन्नो आयुष्टे विश्वतो दददमग्निर्वरेण्यः पुनस्ते प्राण आयति पराय क्ष्मगुं सुवामिते आयुर्दा अग्ने अविशोषुषाणो घृतप्रतीको घृतयो निरेधे घृतं पीत्वा मधुचारुगव्यं पितेव पुत्रमभिरक्षितादिमं तस्मै ते प्रतिहर्यते जातवेदो विचर्षणे अग्ने जनामि सुष्ठितिं देवस्परिप्रथमं जज्ञे अग्नस्मद्वितीयं परिजातवेदाः तृतीयमप्सृणृमणा अजस्समिन्दान येनञ्जरते स्वाधीः सुजिप्पावकवन्द्योऽग्ने बृहद्विरोचसे त्वङ्घृतेभिराहुतः
दृशानो रुक्मवर्यावद्यौ दुर्दर्शमायुश्रिये रुचाणः अग्निरमृतो अभवद्वयोभिर्यदेनं द्यौरयनयः सुरेताः आयदिशे नृपतिं तेजानुःशुचिरेतो निषक्तं द्यौरभीके अग्निशब्दमणवद्ययुवानग्स्वादयञ्जनयः सोदयच्च स तेजीयसा मनसा त्वोतबुत शिक्षस्वपत्यस्य शिक्षोः अग्नेरायो नृतमस्य प्रभूतौ भूयामते सुष्टुतयश्च वस्वः अग्ने सहन्तमामरद्युम्नः स प्रासहारयिं विश्वायच्चर्षणीरभ्यासा वाजेषु सा सहतु तमग्ने पृतनासहगुं रयुगुं सहस्व आभरां त्वगुंसि सत्यो अद्भुतो दाता वाजस्य गोमतः वक्षान्नाय वशान्नाय सोमपृष्ठाय वेदसे सोमैर्विधेयमाग्नये वद्माहि सूनो अस्यद्मसद्वाचक्रे अग्निर्जन्षाज्यमान्नं सत्वन्नवोर्जसनवोर्जन्ता राजेव जेर्वृक्षेक्षेष्यन्तः अग्न आयोगुंसि पवस आसुवोर्जमि सञ्चनः आरे भादस्वदुच्छुनाम् अग्ने पवस्वस्वप अस्मे वच्चर्सुवच्चस्सु वीर्यं ददत्पोषगुं रयिं हयीम् अग्ने पावकबृहिषा मन्द्रया देव जिह्वयाम् आदेवान् वक्षि यक्षिषां सनःपावकदीदिवोऽग्ने देवागुम् इहावहाम् उपयज्ञगुं हविश्चनः अग्निः शुचिव्रतमः शुचिर्विप्रः शुचिकविः शुचिरोचत आहुतः उदग्ने शुचयस्तव शुक्राभ्राजन्त ईरते तव ज्योतिगुष्यश्चयः त्वमग्ने रुद्रो असुरो महो दिवः त्वगुं सद्दो मारुतं पृक्षयीषिषे त्वं वातैररुणैर्यासि सङ्गयः त्वं पूषार्धतः पाशुनुत्मनाम् देवा देवेषु श्रयध्वं प्रथमा द्वितीयेषु श्रयध्वं द्वितीयास्तृतीयेषु श्रयध्वं तृतीयाश्चतुर्देषु श्रयध्वं चतुर्दाः पञ्चमेषु श्रयध्वं पञ्चमा षष्ठेषु श्रयध्वं षष्ठा सप्तमेषु श्रयध्वं सप्तमा अष्टमेषु श्रयध्वं अष्टमा नवमेषु श्रयध्वं नवमा दशमेषु श्रयध्वं दशमा एकादशेषु श्रयध्वं एकादशा द्वादशेषु श्रयध्वं द्वादशास्त्रयोदशेषु श्रयध्वं त्रयोदशा चतुर्दशेषु श्रयध्वं चतुर्दशा पञ्चदशेषु श्रयध्वं पञ्चदशा षोडशेषु श्रयध्वं षोडशा सप्तदशेषु श्रयध्वं सप्तदशा अष्टादशेषु श्रयध्वं अष्टादशा एकान्नविगुंसेषु श्रयध्वं एकान्नविगुंसा विगुंसेषु श्रयध्वं विगुंसा एकविगुंसेषु श्रयध्वं एकविगुंसा द्वाविगुंसेषु श्रयध्वं द्वाविगुंसा त्रयोविगुंसेषु श्रयध्वं त्रयोविगुंसाश्चतुर्विगुंसेषु श्रयध्वं चतुर्विगुंसा पञ्चविगुंसेषु श्रयध्वं पञ्चविगुंसा षड्विगुंसेषु श्रयध्वं षड्विगुंसा सप्तविगुंसेषु श्रयध्वं सप्तविगुंसा अष्टाविगुंसेषु श्रयध्वं अष्टाविगुंसा एकान्नत्रिगुंसेषु श्रयध्वं एकान्नत्रिगुंसास्त्रिगुंसेषध्वं त्रिगुंसा एकत्रिगुंसेषु श्रयध्वं एकत्रिगुंसा द्वा आत्रिगुंसेषु श्रयध्वं द्वा आद्वात्रिगुंसा त्रयस्त्रिगुंसेषध्वं देव आस्त्रिरेकादशास्त्रस्त्रयस्त्रिगुंसाः उत्तरे भवताम् उत्तरवर्त्मान उत्तरसत्त्वानः यत्काम इदं जुहोमि तन्मे समृध्यतां वयज्ञस्यां पतयोरयीनाम् ॐ भूर्भुवस्वः स्वाहा ॐ नमो भगवते रुद्राय त्वमग्ने यचिं शतरुद्रेयम् इति अस्त्राय पटु ॐ भूर्भुवस्वरोमिति दिग्बन्धः आगुंसुषद्वसुरन्तरिक्षसद्दोता वेदिशदतिर्धुरो न सतो नुसद्वरसदसब्जो मसदब्जा गोजारुतजा अद्रिजारुतं बृहतो प्रतद्विष्णुस्तवते वीर्यायां मृगो न भीमः कुचरो गिरिष्टाः यस्योर्षस्त्रिषु विक्रमणेषु अधिक्षयन्ति भुवनानि विश्वां त्र्यम्बकयजामहे सुगन्धिं पुष्टिवर्धनम् उर्वारुकमिव बन्धना मृत्योर्मुक्षीयमामृतातु तस्य पितुर्वृणीमहे वयं देवस्य भोजनं श्रेष्ठगुं सर्वधातमं तुरम्भगस्य धीमहि विष्णुर्योनिं कल्पयतु त्वष्टा रूपाणि पिगुंसतु आशिञ्चतु प्रजापतिः धाता गर्भं ददातु ते ॐ हिरण्यगर्भः समवर्तताघ्रे भूतस्य जातपतिरेक आसीत् सदाधारपृथिवीं द्यामुते मां कस्मै देवाय हविषा विधेमां वरसा नमः
ॐ यः प्राणतो निमिषतो महित्वैकयद्राजा जगतो बभूव य ईशे अस्य द्विपदश्चतुष्पदः कस्मै देवाय हविषा विधेमां शिरसे नमः। ॐ ब्रह्मयज्ञानं प्रथमं पुरस्ताद्विसीमतः सुरुषो वेन आवहां स बुद्ध्या उपमा अस्य विष्टा सतश्च योनिमशतश्च विवहां दृष्ट्या नमः। ॐ महीद्यौ पृथिवी च न यमै यज्ञं मिमिक्षतां पिपृता नो भरीमभिः मनसा नमः। ॐ उपस्वास पृथिवीमुतध्यां पुरुत्रा ते मनुतां विष्टितं जगतो सदुन्दुभे सजोरिन्द्रेण देवैर्दूराद्दवीयो अपसेदशत्रूणो वचसा नमः। अग्नेनय सुपदाराये अस्मान् विश्वानि देववयुनानि विद्वान् योयोद्यस्मज्जुहुराणमेनो भूयिष्ठान्ते नममुक्तिं विधेमां पद्भ्या नमः। ॐ याते अग्ने रुद्रयातनोस्तया नः पाहि तस्या आस्ते स्वाहा याते अग्ने यासया रजासया हरासया तनुर्वरिशिष्टा गह्वरेष्टोग्रम् उचो अपावदीं त्वेषम् उचो अपावदीगुं स्वाहा कराभ्या नमः। यमै यमः प्रस्तरमाहि सीदाङ्गिरोभिः पितृभिः संविधानः आत्वा मन्त्रा आकविशस्तावहं त्वे नारायन् हविषा मादयस्व कर्णाभ्या नमः। उरसा शिरसा दृष्ट्या मनसा वचसा तथा पद्भ्यां कराभ्यां कर्णाभ्यां प्रणामोऽष्टाङ्गमुच्यते।